नमो नमः सर्वेभ्यः। एतावता अस्माभिः गुणसन्धिं दृष्ट्वा वृद्धिसन्धिं प्रति अधुना वयं गच्छामः। तस्मात् प्राक् एका व्यवस्था वर्तते व्याकरणशास्त्रे, उत्सर्ग अपवादविधिः इति नाम्ना सा प्रसिद्धा। तद्विषये किञ्चित् बोधयामि, पश्यामः। हाँ, दृश्यते खलु? पश्यन्तु, उत्सर्ग अपवाद विधिः। तत्र उत्सर्गः इत्यस्य अर्थः कः, अपवाद इत्यस्य अर्थः कः, तं दृष्ट्वा अग्रे सरामः। उत्सर्ग इत्यस्य अर्थः वर्तते सामान्यसूत्रम्। यदा यदा अहम् उत्सर्ग इति शब्दप्रयोगं करिष्यामि अग्रे, तदा तदा अवगच्छन्तु उत्सर्गः इत्यस्य अर्थः वर्तते सामान्यसूत्रं, कामन् अथवा जनरल् रूल्। तथा अपवादः इत्यस्य अर्थः भवति विशेषसूत्रम्, एक्सेप्शन्। उदाहरणार्थम् अस्माभिः तत्र वृद्धिरेचि इत्यस्मिन् सूत्रे गुणापवादः इति तत्र पदं वर्तते। गुणापवादः, अपवादः, अपवादविधिः वर्तते। वृद्धिरेचि इति सूत्रं कस्य अपवादं करोति इति चेत् गुणस्य अपवादं करोति. That becomes exception for guna. Okay, how it becomes, how it works, regarding that little bit. This is prasiddha pankti in grammar. Ena na अप्राप्ते यो विधिः आरभ्यते स अथवा सः तस्य बाधको भवति. अधुना तत्र एन न अप्राप्ते इति उच्यते. न अप्राप्ते इत्यत्र द्विवारं तत्र किं वर्तते, नकारः वर्तते. न इति कथनेन न मा इति तस्य अर्थः. अप्राप्ते इत्यस्य अपि अर्थः न प्राप्ते इति भवति. अधुना नकारद्वयम् अस्ति, नाम किम्, अवश्यं प्राप्ते. अस्य एकं लौकिकम् उदाहरणं वदामि, तेन न प्राप्ते इति क्लियर् भविष्यति. सः फलं खादति इति उच्यते. सः फलं खादति इत्यस्य अर्थः he eats fruit. करेक्ट? यदि अहं वदामि सः फलं न खादति, he doesn't eat fruit, right? So one nakara. And if I use सः फलं खादति, सः फलं न खादति इति न, means what? He khadati, sorry, he eats, that's it. In the similar way, ena prapte ityukte, when it comes, right? Aprapte means if it doesn't, and ena na aprapte means what? Avashyam prapte iti tasya artha. Double negation is done for empathizing same thought, right? Okay, so ena na aprapte iti padam tatra upayuktam kimartham, for empathizing. Otherwise what we can do is avashyam prapte iti tasya artham kurmah saraltaya. अवश्यं प्राप्ते यो विधिः आरभ्यते सः तस्य बाधको भवति. अस्य उदाहरणं किं, यद् अस्माभिः पठितं गुणसन्धि तथा वृद्धिसन्धि तम् एव पश्यामः. आद्गुणः इति सूत्रं, तस्य अर्थः अवर्णात् अथवा आवर्णात् अचिपरे भवति चेत् पूर्वपरयोः स्थाने गुणादेशः भवति इति तस्य अर्थः. अस्य सामान्यसूत्रं वर्तते, यस्य आकारः अथवा स्पेस विशालः भवति, यस्य कार्य कर्तुम् अधिकं स्थानं वर्तते, तत् सामान्यसूत्रम् इति उच्यते. यस्य स्पेस बहु लघु वर्तते अथवा यस्य कृते स्पेस एव न भवति, तत् अपवाद इति कथ्यते. निरवकाशः अपवादः. निरवकाशं अपवादस्य बीजम् इति उच्यते.
नाम यदि अस्य सूत्रस्य कृते कार्यकरणार्थं स्पेस एव न लभ्यते, एरो न दृश्यते तत्र, हाँ, यदि अस्य सूत्रस्य कृते कार्यकरणार्थं यदि स्पेस एव न लभ्यते, स्थानम् एव न लभ्यते चेत् एतत् सूत्रम् अस्य सूत्रस्य अपवादं भवति। अधुना पश्यन्तु, एकम् उदाहरणं पश्यामः। कृष्ण एकत्वम् इति उदाहरणम् अस्माभिः पठितं। कृष्ण प्लस् एकत्वं। कृष्ण एकत्वम् इत्यत्र किम् अभूत्? आद्गुणः इति सूत्रं प्राप्नोति। आद्गुणः अवर्णात् अचि परे कृष्ण इत्यत्र अकारः अस्ति, एकत्वम् ए अच् प्रत्याहारे आगच्छति, अनेन किम् अभूत्? आद्गुण इति सूत्रं तत्र अवश्यं प्राप्यते। अधुना एतां पंक्तिं सम्यक्तया अवगच्छन्तु। अवश्यं प्राप्ते अथवा येन न अप्राप्ते यः विधिः आरभ्यते, अधुना नूतन विधिः आरभ्यते। कः विधिः? वृद्धिरेचि। वृद्धिरेचि इत्यस्य अर्थः कः? अवर्णात् अथवा आवर्णात्, अहम् इतोपि सरलं कृत्वा वदामि, अकारात् एचि परे। अधुना एचि परे इति नूतनः विधिः आरब्धः, वृद्धिरेचि इति खलु। सः विधिः, यः विधिः आरभ्यते सः तस्य नाम कस्य? पूर्वस्य आद्गुणस्य। तस्य किं भवति? बाधको भवति। अयमेव अस्याः पंक्तेः अर्थः। येन न अप्राप्ते अथवा अवश्यं प्राप्ते, आद्गुणः इति तु अवश्यं प्राप्त वर्तते। कुत्र? कृष्ण प्लस एकत्वम् इत्यत्र अवश्यं प्राप्यते एव। प्राप्ते सति, अवश्यं प्राप्ते सति यदि कश्चन नूतनः विधिः आरभ्यते, सः विधिः आद्गुणस्य स्यात् अथवा तत्र किमपि अन्यदपि सूत्रं तथा तादृशं भविष्यति। सामान्यसूत्रं तस्य अपवादः कश्चन सूत्रं तत्र भविष्यति। स्थाने स्थाने तस्य अभ्यासं करिष्यामः। अधुना अस्मिन् विषये अयं विधिः आरब्धः आसीत्। तत् आरब्धे सति इदं नूतनं सूत्रम् आरभ्यते चेत् इदं सूत्रम् अस्य सूत्रस्य अपवादं भवति इति अर्थः। तावदेव। इदम् अवगतम्? तदेव थॉट पुनः एक्सप्लेन करोमि। आद्गुणः इति सामान्यसूत्रं, जनरल रूल, हाँ, तत्तु अवश्य प्राप्तः वर्तते। आद्गुणः अवश्य प्राप्तः वर्तते, किन्तु वृद्धिरेचिः इति अपवादसूत्रं भवति। यतोहि तस्य कृते निरवकाशः वर्तते। अधुना निरवकाशः कः? तस्य कृते अग्रिमं स्लाइड् वर्तते। अस्तु, अत्र केवलम् एवम् अवगच्छन्तु। वृद्धिरेचि इति सूत्रम् एक्सेप्शन वर्तते। सः गुणस्य किं करोति? अपवादं करोति इति तस्य अर्थः। तदेव अस्याः पंक्तेः अर्थः एवं कृतः। अवश्य प्राप्ते सति नाम आद्गुण प्राप्ते सति। अधुना अयम् अर्थः मया इतः स्वीकृतः, अयमेव अर्थः अस्ति इति न। सूत्रे सूत्रे अयम् अर्थः भिन्न भिन्न भविष्यति। अनयोः सूत्रयोः दृष्ट्या मया अयम् अर्थः कृतः। अवश्य प्राप्ते सति कः? अवश्य प्राप्तः कः? आद्गुणः। आद्गुणः प्राप्ते सति यः विधिः आरभ्यते, यः विधिः नाम कः विधिः? वृद्धिः इति आरभ्य सति सः विधिः गुणादेश, सः वृद्धिः इति विधिः तस्य नाम गुणस्य बाधको भवति इति सरलः अर्थः। एतावता यदि स्पष्टं चेत् अग्रे सरामः। अस्तु, अधुना उदाहरणं किम् अस्ति? कृष्ण प्लस एकत्वं। सरलः विचारः वर्तते, अधिकं तत्र क्लिष्टता नास्ति। कृष्ण अधिक एकत्वम्। अत्र कृष्ण उत्तर अकारः वर्तते, एकत्वम् इत्यत्र स्वरत्वम् अस्ति। स्वरत्वम् अस्ति इति चेत् आद्गुणः इति सूत्रेण
अवर्णात् अचिपरि इत्यनेन गुणादेशः प्राप्तः। अस्य एवमेव बहु दीर्घम अथवा इसका बहुत ज्यादा स्पेस है कार्य करने के लिए। उसी के बीच में एक सूत्र आ जाता है वृद्धि रेचि। अवर्णात् एचि परे इति कथितम्। अधुना वस्तुतः अत्र किं भवति, अर्थः अत्र एव तत्र भेदः वर्तते। अचि एचि तावदेव, अवर्णात् अवर्णात् उभयत्र समानं वर्तते। अधुना किं भवति, निरवकाशम् इति किं वर्तते तद्विषये किञ्चित् बोधयामि। निरवकाशः नाम किम्? अत्र कस्य कृते निरवकाशः वर्तते? अवकाशः एव नास्ति, कार्यं कर्तुं तत्र अवकाशः न विद्यते। कस्य? वृद्धि इत्यस्य। यदि इदं सूत्रं पश्यामः, आद्गुणः एव अत्र सर्वत्र प्राप्यते। वृद्धिरेचि इत्यस्य कृते कुत्रापि कार्यं कर्तुं प्लेस् नास्ति। कृष्ण एकत्वम् इत्यस्मिन् उदाहरणे साक्षात् आद्गुणः प्राप्नोति इति कृत्वा वृद्धिरेचिः इत्यस्य कृते तत्र स्पेस् नास्ति कार्यं कर्तुं, नाम सः निरवकाशः इति उच्यते वृद्धिः। हाँ, यत्र यत्र वृद्धिप्रदेशः वर्तते तत्र सर्वत्र गुणस्य अवश्यं प्राप्ति भवति। उदाहरणं यदि पश्यामः, कृष्ण प्लस एकत्वं, वस्तुतः वृद्धिप्रदेशः वर्तते, नाम वृद्धि आदेशः प्राप्नोति, किन्तु तत्रापि गुणस्य अवश्य प्राप्ति वर्तते। एतावता स्पष्टम्? अवश्य प्राप्तिः वर्तते। अतः वृद्धेः कृते कुत्रापि कार्यं कर्तुम् अवकाशः नास्ति। साक्षात् किं भवति, सर्वप्रथमम् एवम् अवगच्छन्तु। यत्र यत्र उदाहरणं भवति तत्र तत्र साक्षात् प्रथमं सूत्रं किम्, आद्गुणः इति सूत्रम् अस्माभिः पठितम् इति कृत्वा तत् सूत्रं तत्र आगच्छति एव, तेन सूत्रेण एव कार्यं क्रियते इति कृत्वा वृद्धि इत्यनेन तत्र किमपि स्थानं न लब्धम्। यदा यदा किमपि सूत्रं स्थानम् एव न प्राप्नोति कार्यं कर्तुं, तदा तत् सूत्रम् अपवादसूत्रं भवति इति अर्थः। यदा यदा अस्य कृते अवकाशः नास्ति कार्यं कर्तुं, तत् अपवादसूत्रं भवति इति तस्य अर्थः। एतावता स्पष्टम्? अधुना निरवकाशः अपवादस्य बीजं, नाम यदा अस्य कृते निरवकाशः वर्तते, स्थानम् एव नास्ति, तदा तत् अपवादस्य बीजम् अभूत् इति कृत्वा वृद्धिसूत्रस्य एकोऽपि प्रदेशः कार्यार्थं न लब्धः। अतः निरवकाशत्वात् इदं सूत्रं गुणसूत्रस्य अपवादः भवति इति तस्य अर्थः। अस्तु, अधुना एतत् स्पष्टं यदि अस्ति चेत् पुनः सूत्रं प्रति गच्छामः। सरलतया एवं सामान्यसूत्रं विशेषसूत्रं, विशेषसूत्रं सर्वदा अपवादसूत्रं भविष्यति इति अर्थः। सरलतया एवमेव। यदि एतत् सर्वं नावगतं चेत् यदा यदा सामान्यसूत्रं भवद्भिः ज्ञायते, विशेषसूत्रं यदि तत्र आयाति चेत् विशेषसूत्रं सामान्यसूत्रस्य अपवादं करोति इति अर्थः। एतत् त्यजन्तु, एतत् नास्ति महत्वपूर्णम्। एतत् अधुना न बोधयामि। अत्र अपवादसूत्रम् एव महत्वपूर्णं वर्तते, तद्विषये किञ्चित् बोधयामि। अपवादविधिः उदाहरणम् एवं स्थापितम्। अपवादसूत्रं, निषेधसूत्रं, नियमसूत्रम् इति प्रकारत्रयं पुनः तत्र सूत्रेषु भवन्ति। तत्र एक अपवादसूत्रम् एव अत्र आवश्यकं वर्तते। अपवादसूत्रम् इत्यस्य कृते एकम् उदाहरणम्, all the residents of Gurukula get an apple. This is the example. Means what?
सर्वेपि गुरवः गुरुकुलवासीयाः सेवफलं प्राप्नुयुः इति सामान्यविधिः वर्तते। सामान्य आदेशः तत्र अस्ति, उत्सर्गविधिः वर्तते। किन्तु यदि तत्र कश्चन वदति टीचर्स गेट एन ऑरेंज, सर्वेपि अध्यापकाः, गुरुकुलस्य अध्यापकाः नारङ्गफलं प्राप्नुयुः, यदि एवम् उच्यते चेत् this statement becomes अपवाद for previous statement, right? This is called apavada vidhi. So if in first sutra, if it says avarnat achipare purvaparayoho ekah gunah syat, tatah anantaram yadi uchyate avarnat echipare vriddhirekadesha syat chet, vriddhihi becomes apavada for samanya sutram tavadeva artha. अस्तु, अधुना पुनः सूत्रं प्रति गच्छामः। पश्यन्तु, आद्गुणः इति पठितं, ततः अनन्तरम् इदं सूत्रम् आगतम्। इदं सूत्रं किं वदति? वृद्धिरेचि इति उच्यते। वृद्धिरेचि इत्यनेन अर्थः स्पष्टः, सः गुणस्य अपवादः भवति। अपवादः कथं भवति इति कृत्वा मया सर्वं प्रदर्शितं। यदि किमपि स्थानम् इत्यादिकं न प्राप्नोति, किन्तु यदि नूतनः विधिः आरब्धः अवश्यं प्राप्तेपि, तदा नूतनः यः विधिः वर्तते सः पूर्वविधेः अपवादं करोति इति तस्य अर्थः। अवश्यं प्राप्तेन नाप्राप्ते यो विधिः आरभ्यते सः तस्य अपवादो भवति इति पङ्क्ति महत्वपूर्णा आसीत्। अस्तु, अत्र सर्वत्रापि गुणादेशः तु प्राप्तः एव, तत् प्राप्तेपि वृद्धिरेचि इदं नूतनं सूत्रम् आयाति। तेन सूत्रेण गङ्गौघः, देवैश्वर्यं, कृष्णौत्कण्ठ्यम् इति भवति इति तस्य अर्थः। तावदेव। अधुना वृद्धिरेचि इति अवगतं। कृष्णैकत्वम् इत्यस्य अर्थः अत्र अस्ति कृष्णस्य एकरूपता। ततः गङ्गौघः इति पञ्चमपङ्क्ति, गङ्गायाः जलस्य वेगः इति तस्य अर्थः। जलस्य वेगः, ओघः नाम जलस्य वेगः। देवैश्वर्यम् इत्यस्य अर्थः कृतः देवानाम् ऐश्वर्यम् इति। कृष्णोत्कण्ठ्यम् इत्यस्य अर्थः कृष्णस्य अथवा कृष्णः वा उत्कण्ठा इति तस्य अर्थः। एवं यदि स्पष्टं स्यात् चेत् अग्रिमं सूत्रं प्रति गच्छामः। अधुना अस्माभिः किं किं पठितम्? आद्गुणः, इको यनचि एचो यवायावः, आद्गुणः तथा वृद्धिः। अधुना एतत् सूत्रं त्यजामः। अहं वृद्धिरेचि इत्यस्यापि अपवादसूत्रं पूर्वं बोधयामि, तत् अवश्यं पठनीयं पूर्वम्, एतस्मात् प्राक् तत् पठनीयं भवति परम्परायां। देन् वी विल् कम् बेक् टु एतदत्युत्सु। अस्तु, अधुना एतत् सूत्रम् अस्ति खलु एङ्गिपररूपं, तत् सूत्रं पूर्वं पठामः। अनुवदन्तु। एङ्गिपररूपम्। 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 एङ् प्रत्याहारे के वर्णाः भवन्ति? एङ् इति प्रत्याहारः। एतत् सर्वम् अधुना मनसि भवेत्। ए ए ओ ए तथा ओ। ए ओङ् इति माहेश्वरसूत्रम्। एङ् इति कथनेन ए प्लस् ओ इति स्वरद्वयम् आगच्छति। अस्तु, तस्य सूत्रस्य अर्थः कः? आत् उपसर्गात् एङ्गादौ धातौ पररूपम् एकादेशः स्यात्। नाम किम्? यदि तत्र अकारान्त कश्चन उपसर्गः भवति, अकारान्तः तत्र उपसर्गाः अधुना अत्र वदिष्यन्ते।
उपसर्गः के इति चेत् प्र, परा, अप, सम, क्षम्यतां सम, अनु, अव, निस्, निर्, दुस्, दुर्, वि, आङ्, नि, अधि, अपि, अति, सु, अधि उत्, अपि अभि, अति प्रति, सु परि, उप। एतेषु उपसर्गेषु अकारान्त उपसर्गाः के इति चेत् प्र, परा, अप, अव, उप इति। प्र, परा, अप, अव, उप एते अकारान्त उपसर्गाः। तेषु अपि केवल अकारान्त यदि स्वीक्रियन्ते चेत् प्र, अप, अव, उप एते चत्वारः एव। अधुना उच्यते, पश्यन्तु, आत् नाम अकारान्तात् उपसर्गात् एङ्गादौ धातौ परे सति। यदि एङ् नाम किम्, ए तथा ओ आदौ विद्यते यस्य धातोः, उदाहरणार्थं किम् उच्यते, एजते, एज् टु कम्पनी इति धातु वर्तते, एज् टु कम्पनी। लिखन्तु अधुना एकम् उदाहरणं वर्तते। प्र इति उपसर्गः, लेखनस्य आवश्यकता नास्ति, अत्र एव बोधयामि। अस्तु, प्र प्लस एजते, एज् टु कम्पनी धातु वर्तते। सूत्रार्थं पश्यामः। आत् उपसर्गात् प्र इति उपसर्गः अस्ति खलु, चेत् अकारान्तात् उपसर्गात् एजादि धातु नाम किम्, एङ् धातु वर्तते। एकारादि धातु यदि वर्तते अथवा ओकारादि यदि धातु वर्तते यस्य आदौ एकारः वर्तते, तादृशः धातु कः, एज् कम्पने एजते इति धातु। तदा किं भवति, पूर्वपरयोः स्थाने पररूपम् एकादेशः भवति। अयम् अकारः यः विद्यते खलु, सः पररूपो भवति इति अर्थः। नाम किं भविष्यति, प्रेजते। अधुना वदन्तु, एतत् सूत्रं स्पष्टं, सूत्रार्थं स्पष्टं खलु? यदि नास्ति चेत् पृच्छन्तु, अवश्यं पृच्छन्तु। आम् आम् स्पष्टम्। अधुना पुनः सामान्यसूत्रं प्रति गच्छामः। सामान्यसूत्रं किम्, आद्गुणः प्राप्नोति वा अत्र, अवर्णात् अचि परे आद्गुणः अपि प्राप्नोति, वृद्धिरेचि प्राप्नोति वा? वृद्धिरेचि अपि प्राप्नोति। प्र प्लस प्लस ए अकारः अस्ति, अकारात् परे एकारः अस्ति। अधुना किं किम् अभूत् पश्यन्तु। अधुना आद्गुणः अपि प्राप्तं, वृद्धिरेचिः अपि प्राप्ता। सूत्रद्वयं प्राप्ते सति तत्र किम् उच्यते, नूतनं सूत्रम् उच्यते 6191। वृद्धिरेचि इति अवश्यं प्राप्ते, गुणादेश अवश्यं प्राप्ते। यः विधिः आरभ्यते सः पूर्वसूत्रस्य किं भवति, अपवादः भवति इति तस्य अर्थः। नाम किम्, एतत् सूत्रं गुणस्यापि अपवादः, वृद्धिरेचि इत्यस्यापि अपवादः। एवमेव अपवादविधिः तत्र प्रवर्तते, उत्सर्ग अपवादविधिः एवमेव अवगन्तव्यः। अस्तु, अधुना पुनः उप प्लस ओषति इति उदाहरणम्। उप प्लस ओषति। अधुना उप इति उपसर्गः, ओषति इति ओकारादि धातु, आदौ तस्य ओकारः विद्यते, एङ् इति कथनेन ओकारः स्वीकृतः। अधुना किं किं सर्वप्रथमं किं प्राप्नोति, गुणादेशः प्राप्नोति। गुणादेशेन पूर्वपरयोः एकः गुणादेशः प्राप्तः। तत् प्राप्तेपि अग्रिमः विधिः आरभ्यते, वृद्धिरेचि। वृद्धिरेचि इति प्राप्तेपि अयं नूतनः विधिः आरभ्यते, एङ्गिपररूपम्। अधुना एङ्गिपररूपम् इति कथनेन किं भवति, अवर्णात् उपसर्गात्, अयं पर्टिकुलर् वर्तते, उपसर्गात् अकारात् इति उच्यते। तत्र उपसर्गः स्यात्, उपसर्ग अपि कीदृश उपसर्गः, अकारान्त उपसर्ग। यदि तादृश उपसर्ग वर्तते, अग्रे किं स्यात्,
उच्यते एङ्, सः एङ् अपि कीदृशः धातोः, धात्वादिः यदि वर्तते, धातोः आदौ यदि ए वर्तते अथवा ओ वर्तते, तदा एव अस्य सूत्रस्य कृते प्रवृत्तिर्, अस्य सूत्रस्य प्रवृत्तिर्भवति इति अर्थः। अनेन सूत्रेण किं भविष्यति अधुना, उप प्लस ओषति इत्यत्र पररूप आदेशः भवति। उप प्लस ओषति इत्यत्र परः कः स्वरः, कः परस्वरः, उच्यन्तु, अ वदन्तु। हाँ? अ परः, परः नाम अग्ले, ओ अग्लः। पर ओके ओ ओ हाँ, अकारः पूर्वस्वरः, ओ इति परस्वरः, परस्वर परस्वर परस्वरः अस्ति, ओके पररूपः भवति, अकारः पररूपः भवति, नाम अकारः ओकारे परिवर्तते इति अर्थः। अत्र उपौषति इति न भवति, हा, वृद्धि न भवति इति स्मर्, तस्मात् एङ्गिपररूपम् अयं विधिः वृद्धिरेचि इत्यस्य कृते अपवादः वर्तते। नाम यदा यदा उपसर्गात्, अकारान्त उपसर्गात् एजादि धातु वर्तते, एजादि नाम एङ्गादि धातु खलु, तदा तदा किं किं भवति, पररूपं भवति इति तस्य अर्थः। अधुना एकं सरलं विषयं बोधयामि। किं भवति, अष्टाध्याय्याम् अथवा लघुसिद्धान्तकौमुदौ सर्वप्रथमं ते किं बोधयन्ति, सामान्यसूत्रं बोधयन्ति। सामान्यसूत्रबोधनानन्तरं ते स्थाने स्थाने यथास्थानम् अपवादविधिं बोधयन्ति। अधुना तैः सर्वप्रथमं गुणादेशः बोधितः सामान्यसूत्रं, ततः वृद्धिरेचि, ततोपि एङ्गिपररूपम्। अधुना एङ्गिपररूपम् इत्यस्य कृते अपि अपवादः भवति। यदि तत् पश्यामः चेत्, अधुना एतत् सूत्रं यदि अवगतम्, एतस्य सूत्रस्य अर्थं पुनः क्रमेण यदि आगच्छामः तदा पुनः बोधयिष्यामः। अधुना अग्रिमं सूत्रम्, एतेधत्युत्सु इति अग्रिमं सूत्रम्। अस्य अर्थं पश्यामः। अवर्णात् एजाद्योः एति एधत्योः उठि च परे वृद्धिरेकादेशः स्यात् इति अस्य अर्थः। हाँ? कथं पुनः अवगच्छन्तु। पूर्वनिमित्तं किम् अस्ति, अवर्ण, पूर्वनिमित्तं परनिमित्तम् इति अवगच्छन्तु। हाँ, पूर्वनिमित्तं सर्वदा पञ्चम्या विभक्त्या बोध्यते, अवर्णात् इति पञ्चमी विभक्ति। सप्तमी विभक्त्याम् अथवा विभक्तौ यद् यद् आगच्छति तत् परनिमित्तं भवति। अस्मिन् सूत्रे पूर्वनिमित्तम् अस्ति अवर्णात्, नाम ह्रस्व अकारात् अथवा आकारात्। यदि एजादि वर्तते, एजादि धातु, एति धातु, एधति धातु अथवा उठी, एते परे विद्यन्ते चेत् उभयोः स्थाने, पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति इति अस्य अर्थः। एतद् अवगतं। सूत्रार्थम् एकवारं पुनः अवगच्छन्तु। अवर्णात् नाम अकारान्तात्, परे किं किं स्यात्, निमित्तं किम् अस्ति, परनिमित्तम् एजाद्योः इति उक्तम्। हा, एच् इति कथनेन ए, ओ, ऐ, औ एते वर्णाः यस्य आदौ भवन्ति तादृशः धातुः। तेषु अपि के उच्यते एति, अत्र एति वर्तते, एति नाम इण्गतौ इति धातु वर्तते, तस्य एकं रूपं भवति एति नाम गच्छति, एति इति रूपम्। अग्रिमः धातुः एध्, वृद्धौ इति वर्तते, तस्य एधति इति रूपं भवति, एति एधत्योः इति सप्तमी विभक्ति, द्विवचन, एति एधत्योः। उदाहरणार्थं
हरियोः तथैव एति एधत्योः द्विवचनम्। अस्तु, इतोपि एकम् उठी, तत्र कश्चन शब्दः आगमिष्यति, उठ इति शब्दः, ऊह इत्यादिकं तस्य रूपाणि भवन्ति, तत् पश्यामः। एते यदि परे विद्यन्ते तदा पूर्वपरयोः स्थाने वृद्धिरेकादेशः भवति। अधुना एतत् सूत्रं कस्य अपवादं करोति जानन्ति वा, अवगच्छन्ति वा? न, अधुना एव पठितं खलु एङ्गिपररूपं। तत् सूत्रं किं वदति स्म? तत् सूत्रं वदति स्म, यदि अवर्णात् उपसर्गात्, यदि उपसर्गः भवति अवर्णान्त, ततः परे के धातवः? एङ् धातवः। एङ् नाम एजादि, यस्य आदौ एकारः वर्तते, यस्य आदौ ओकारः वर्तते, तादृशः यदि धातु वर्तते चेत् पूर्वयः अकारः वर्तते सः पररूपः भवति इति तस्य अर्थः। प्रेजते तथा उपोषति इति उदाहरणद्वयम् अस्माभिः दृष्टम्। अधुना अत्र उदाहरणं पश्यन्तु, तेन स्पष्टं भविष्यति। उप प्लस् एति इति वर्तते। उप प्लस् एति, अत्र क्रमेण किं किं प्राप्नोति? आद्गुणः इति प्राप्नोति। सामान्यसूत्रं वर्तते, अवर्णात् अचि परे, अचि इति कथनेन कोऽपि स्वरः ग्राह्यते चेत् आद्गुणः प्राप्ते सति तत्र पुनः नूतनः विधिः आरब्धः, वृद्धिरेचि। वृद्धिरेचि अपि प्राप्ते पुनः एङ्गिपररूपम्। एङ्गिपररूपम् इति प्राप्तेपि नूतनः विधिः वर्तते, एतेदत्युत्सु। तेन किं भवति? इदं सूत्रम् एतेषां सर्वाणाम् अपवादं करोति, सर्वेषाम् अपवादं करोति। तेन किम्? अवर्णात् यदि पर्टिकुलर धातु, अत्र तु साक्षात् पर्टिकुलर धातुः उक्त, कः धातु? एति धातु, एधति धातु इति पर्टिकुलर्ली विशेषतया उक्तत्वात् यदि एति धातु वर्तते चेत् तत्र वृद्धि एव भवेत्, पररूपं न भवेत् इति तस्य अर्थः। एतद् अवगतम्? पररूपस्य अपवादं कथम् इति चेत्, यद्यपि तत्र उप इति उपसर्गः तु अस्ति एव, किन्तु धातौ कः भवेत्? एङ् इति उक्तमासीत्। एङ् वस्तुतः एति इत्यत्र इन् धातु वर्तते, तस्य मूल रूपम् इन् वर्तते, रूपं भवति एति, किन्तु धातोः आदौ एव एकारः स्यात् इति कंडीशन तत्र आसीत्। अयं धातुः तु एकारादि नास्ति, इकारादि वर्तते। इन् गतौ इति धातु, तस्य एकं रूपं भवति एति, तत्तु त्यज्यते। हा, इति कृत्वा पररूपम् अत्र न प्रवर्तते चेत् अत्र किं भवति? यदि एजादि धातोः अपि एति इति रूपं वर्तते चेत् तत्र वृद्धिः एव भवेत् इति पर्टिकुलर्ली उक्तम्। इति कृत्वा तत्र उपैति इति अल्टिमेट फॉर्म भवति। तथैव अवर्णात् एति इति स्पष्टम्, एधति इति धातु, एधति इति रूपं यदि परे वर्तते चेत् तत्र वृद्धिः एव कर्तव्यः इति अर्थः। अधुना तत्र यदा यदा, अधुना पश्यन्तु, पररूपम् इति सूत्रम्, अवर्णात् उपसर्गात् अग्रे यदि कोऽपि एकारादौ धातु वर्तते, ओकारादौ धातु वर्तते चेत् तत्र पररूपं कर्तव्यम् इति उक्तम्। किन्तु इदं सूत्रम् एत्येधत्युत्सु किं वदति? यदि तत्र अकारान्तं किमपि वर्तते, तस्मात् अनन्तरं, तस्मात् परं यदि पर्टिकुलर्ली एति इति फॉर्म भवति, एधति इति फॉर्म भवति चेत् तत्र वृद्धि कर्तव्या, न तु पररूपम्। एतावता स्पष्टं स्यात् अधुना? अस्तु, ततः अग्रिमम् उठि इति रूपम् उक्तम्। उठि, अधुना पृष्ठ प्लस ऊह इति एकं रूपं भवति।
तस्य उठ इत्यस्य ऊह भवति, तत् कथं भवति तत् न अत्र किम् आवश्यकं। पृष्ठ प्लस ऊह इति वर्तते, गुणापदे गुणसूत्रं प्राप्नोति, वृद्धिसूत्र सूत्रं तत्र न प्राप्नोति, वृद्धिरिचि इति तु न प्राप्नोति। कस्मात्? तत्र एचि नास्ति खलु, उठ इत्यत्र उकारः वर्तते, एच् मध्ये नागच्छति, किन्तु रूपं तु पृष्ठौः इति लभ्यते। तस्य कृते पाणिनिजी वदति एति एधति उत्सु, एते यदि परे विद्यन्ते चेत् तत्र वृद्धिः कर्तव्या। सूत्रस्य अयम् एव अर्थः। पश्यन्तु, एति, एधति तथा उठि, एते त्रयः शब्दाः यदि परे विद्यन्ते चेदेव तत्र वृद्धिः भवेत् इति तस्य अर्थः। पृष्ठौः इति तस्य वृद्धिः भवति। वस्तुतः तत्र केवल गुणादेशः प्राप्तः आसीत्, पृष्ठ प्लस उह, किन्तु तम् अपि प्रबाध्य इदं सूत्रं प्रवर्तते, अनेन सूत्रेण वृद्धिः भवति इति तस्य अर्थः। अधुना प्रतिपदं तत्र एक्सप्लेन् करिष्यते। एजाद्योः इति किमर्थं स्थापितम् इति तस्य पुनः प्रश्नः भविष्यति। तत् अधुना वदिष्यामि चेत् बहु अधिकं तत्र लोड् भविष्यति इति मन्ये खलु। अस्तु, न अहं तु बोधयिष्यामि, मम कृते किमपि तत्र पूर्वं पठितम् इति कृत्वा तत्र किन्तु भवन्तः एतत् सर्वं यदि सम्यक्तया अवगच्छन्ति चेत् उचितं। ततः पुनः अयं विषयं प्रति पुनः श्वः गच्छामः, नाम अग्रिमे पाठे तु गच्छामः एव। बोधयामि, एतत् बोधयामि। अस्तु, निमेषद्वयमस्ति यदि भवताम् इच्छा वर्तते। एजाद्योः इति किमर्थम् उक्तं? सूत्रे किम् उक्तम्? अवर्णात् एजाद्योः एति एधत्योः उठि च परे वृद्धिरेकादेशः स्यात्। यदि इदं पदं निष्कास्यते, अवर्णात् एति एधति उठि च परे एवमेव स्थाप्यते चेत् तत्र कार्यं प्रचलेत् इति प्रश्नकारः पृच्छति। किमर्थम् एजाद्योः इति स्थापितम् इति चेत्, अधुना पश्यन्तु, तैः किम् उक्तम्? एति इति रूपं स्यात्, एधति इति रूपं स्यात्। यदि तत्र एच् आदि इति न उच्यते चेत् इण् गतौ इति धातु वर्तते, इण् गतौ, तस्य इतः इति एकं रूपं भवति। इतः इति द्विवचनान्तं रूपं। तत्र किम्? इतः इति कथनेन तत्र एजादि नास्ति, एजादि नास्ति इति कृत्वा तत्र गुणादेशः भवति। कस्मात्? धातोः आदौ एज् नास्ति, एच् नास्ति नाम ए ऐ ओ औ इति नास्ति। सः एज् यदि नास्ति चेत् तत्र वृद्धिः न कर्तव्या इति तस्य अर्थः। तेन किं भविष्यति? साक्षात् गुणः एव भवति। एति इति अपि समानधातोः रूपम्, इतः इति अपि तस्य एव धातोः रूपम्। एति इतः यन्ति इति, एति इति एकवचनम्, इतः इति द्विवचनम्। चेत् एतिः इति उक्तं पूर्वम् एजादिं स्थापयित्वा। इदं स्पष्टं वा? यदि सूत्रे एजादि न कथ्यते चेत् उपेत इति रूपं साधयितुं न शक्नुमः। वस्तुतः उपेत इति साधुरूपं यदि अत्र एजादि न स्थाप्यते चेत् अत्रापि उपैतः इति अनिष्टं रूपं भविष्यति। तत् अनिष्टरूपवार